ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं तत्त्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वखल्विदं ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वचनी सत्यं वचनी अवं त्वमाम अववक्तारम अवश्रोतारम अवधातारम अवधातारम अवानुचानवशिष्यम् अवपश्चातात् अवपुरस्तात् अवोत्तरातात् अवदक्षिणातात् अवचोद्वातात् अवाधरातात् सर्वतो मा पाहि पाहि समन्तात् त्वं वाङ्मय त्वं चिन्मयः त्वम् आनन्दमय त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदिदं त्वत्तो जायते सर्वं जगदिदं त्वत्तस्तिष्ठति सर्वं जगदिदं त्वयि लेमेष्यति सर्वं जगदिदं त्वयि प्रत्येति त्वं भूमिरापो नलो निलो नभाः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारतिष्ठोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वं योगिनो ध्यायन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्र त्वं इन्द्र त्वं अग्नि त्वं वायु त्वं सूर्य त्वं चन्द्रमा त्वं ब्रह्म भूर्वस्वरं गणादिपूर्वमुच्चार्य वर्णादि तदन्तरम् अनुस्वारः परतरः अर्धेऽनुसिन्तं तारेण वृद्धम् एततव मनुस्वरूपं गकारपूर्वरूपम् अकारो मध्यरूपम् अनुस्वारचान्तरूपम् बिन्दुरुत्तरूपम् नादसन्धानम् संहिता सन्धिः सैषा गणेशविद्या गणकः ऋषिः निःश्रुतगायत्री छन्दाः गणपतिदेवता ॐ गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणं रदं च वरदं हस्ते भीष्माणमुषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्लाक्तं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणम् अच्युतम् आविर्भूतं च सृष्टयादौ प्रकृते पुरुषात् परम् एवं ध्यायति यो नित्यं स योगी योगिनावरः नमो व्रात्प्रतये नमो गणपतये नमः प्रथमप्रतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। एतत् अथर्षियोधिते स ब्रह्म भूयाय कल्पते स विघ्नेन बाध्यते सर्वतः सुखमेघते स पञ्चमा पापात् प्रमुच्यते सायमदीयानो दिवसकृतं पापन्नाशेति प्रातर्दीयानो रात्रिकृतं पापन्नाशेति सायं प्रातः प्रयुञ्जानो अपापो भवति सर्वत्र दीयानो अविघ्नो भवति धर्मार्थकामोक्षं च विन्दति इदम् अथर्षिषम् अशिष्यान्तेयं योनिमोहाद्यास्यति स पापीयान् भवति सहस्रावर्तनात् ज्ञान्यं कामोदीते तन्तमनेन साधयेत् अनेन गणपतिम् अभिषिञ्चति स वाग्मी भवति चतुर्थ्यां नश्यं जपति स विद्यावान् भवति इत्यर्णवाक्यं ब्रह्मानाचरणं विद्यात् न बिभेति कदाचिनेति यो दुर्वाङ्कुरे जयति स वैष्णोपमो भवति यो लाजिर्जयति स यशोवान् भवति स मेधावान् भवति यो मनुकसहस्रेण जयति स वाञ्छितफलं वाप्नोति यः साज्यस्मै प्रीयति सर्वं लभते अष्टौ ब्राह्मणान् सम्यक् ग्राहीत्वा सूर्यवर्चस्वी भवति सूर्यग्रेमान् नद्यां प्रतिमान् वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते सहस्रभविद् भवति य एवं वेद इत्युपनिषत्। ओम सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावृतमस्तु मा विद्विषावहै। ओम शांति शांति शांति। ओम भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यत्राः स्थिरैरङ्गैस्तुष्टुवांस्तुभिर्विश्वमिदवितमयो। ओम स्वस्तिर इंद्रो वृद्धश्रवाः स्वस्तिर
पूषा विश्वेदाः स्वस्तिरताक्षो अरिष्टनेमि स्वस्तिनो बृहस्पतिर्दधातु ओम शांति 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 श्री गणेशार्पणमस्तु श्री पंत महाराज की जय श्री गुरुदेव दत्त श्री सद्गुरुनाथ दादा महाराज की जय श्री गुरुदेव दत्त।